बालिके अम्बालिके नमानयति सस्य स्वगः श्रुदैकां काम्भीरवासिनीं गायत्री त्रिष्टुपङ्ग्यासः बृहद्स्निहा ककुसूचिभिः सम्यं छन्दसावृता सप्रमारिहयः शुद्धदेव्याः पूर्वे काम्पन्ता मनुदृश्यधीरा अन्वारेभिरेणयो नरस्मिन् जजाग्रतो दूरमुदयति दैवं तदुस्फुतस्य तथैवैरि दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकन्दन्मे मनः शिवसङ्कल्पमस्तु। ओम भूर्भुवः स्वं रं जुं स्वमें जुं रं स्वभुवं भूर्भुवस्सुरूं आपो ज्योतिरसो अमृतः ब्रह्म भूरभुवस्वरूं ओम हरि ओम ओम सहस्रशीर्षा गुरुकः सहस्राक्षः सहस्रपादः भूमिभ्यो सर्वदशवात्यतिष्ठदशाङ्गुलं गुरुक एवेदगो सर्वं जलभूतं च माहुतामृतवस्येषानो जगन्मेनातिरोहति तावानस्य महिमादो जयं च पूरुकः पादोश्च विश्वा भूतानि त्रिपादस्य मृतं देवे त्रिपादोर्धौदत्पुरुकः पादोष्येय भवत् पुनः ततो विक्रमशासनो नसने हवि ततो विराट जायत विराजो अधिपूरुकः सजातो अध्यरिष्यत पश्चात् भूमिमतो पुरः तस्मादन्या सर्वभूतः क्षमानिजनीरे छन्दा घोषिजनीरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्दजे केशो भयादतः गावो अजनीरे तस्मादस्माज्जाता अजावयः तञ्जनम्बरे के प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजं दशाद्यारिकयश्च जयजत्पुरुषं यददुः कथिता व्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्रह्मणो शमुखमासीर्बाहुराजन्यः कृतः ऊरु तस्य यद्वैश्यः पदव्यादो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुष्य प्राणस्य मुखादग्निरजायत अभ्यासीरन्दरिक्षगो शेषणोद्योः समवर्तता पदव्यां मृदिशा श्रोत्रा तथा लोका अकल्पयन् देवाजिज्ञमतन्वदावशन्तोष्यासेदाजङ्ग्रेकमैदमा सरदवे सप्तास्यासन् परिदयस्त्रीः सप्तसमिदः कृताः देवाजिद्यन्तन्वान अवदनन् पुरुषं वसुमजन्देन जन्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानः सचन्दर पूर्वे साध्याः सन्ति देवाः संवृतः पृथिव्यैरसा विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधरूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे भेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था व्रियते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् अधस्फुर्भुवनानि विश्वाजो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्नाजुस्त्वेव
ब्राह्मणो विद्यास्तस्य देवा अशन्वसे श्रेष्ठते लक्ष्मीश्च पत्न्या बाहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनो जातं इष्णन्निखाणामो महिखाण सर्वलोकं महिखाण ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् अस्तिनादा प्रमोदिनी श्रियं देवीमुपौवह्ये श्रीर्मा देवीजुश्रुतां कां सोऽस्मितां ब्रह्मप्राकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवह्ये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मे न सतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽतः तस्य फलानि तपसानुदन्तो मायान्तराय सभाया लक्ष्मी ओहेतु मामदेवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेधिं ददातु मे श्रुतिभाषामलं ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूदेमसमृद्धिं च सर्वां निर्णुद मे गृहा गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणीं ईश्वरिज्ञो सर्वभूतानां तामिहोपवह्ये श्रियम् मनसा काममाकुतिं वाचा सत्यमसीमहे पशूनां रूपवर्णस्य मयि श्रीश्रयताम्यसा कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतावच मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं जातवेदो महावः आर्द्रां यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां निम्नं प्रभुतं गावोराश्वश्वानविन्देयं वरुषानहम् यशुचि प्रयतो भूत्वा जुभियादाजमन्वहम् सूक्तं पञ्चदशर्षं च श्रीकाम सततं जपेत् ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रियं वरदसमायुष्यमारोग्यमाविदायशोभमानमय्यते धान्यं धनं वर्षं बहुशलाभं संवत्सरं दीर्घमायुः ॐ भूर्भुवः ॐ रं जुं समे